ओम श्री गुरुभ्यो नमः। हरिः ओम। श्री आदित्य हृदय स्तोत्रम् न्यासम् अस्य श्रीहादित्य हृदय स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः। श्री आदित्यात्मा सूर्य नारायणो देवता सर्वत्र जय सिद्ध्यते जपे विनियोगः। अथ ध्यानम्। जयतु जयतु सूर्यं सप्तलोकैकदीपम् किरणशमितपापम् क्लेशदुःखस्य नाशम् अरुणगिरिनगम्यम् आदिमादित्यमूर्तिम् सकलभुवनवन्द्यम् भास्करं तं नमामि। तथो युद्धपरिश्रान्तम् समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीन्द्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पार्थिगभस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो दनदत्तालः यमः सोमो यपाम्पतिः पितरो वसवस्ताद्याः अश्विनौ मरुतो मनुः वायुर्वह्नि प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वसहस्राचिः सप्तशक्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्डहंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भेतिते पुत्रः शङ्कः शिशिरनाशनः व्योमनास्नस्तमो भेदिः ऋग्युच सामपारग घनवृष्टिरपां मित्रः विन्ध्यवीतिप्लवङ्गवः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये धिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय तारंगाय नमो नमः नमः पद्मप्रबोधाय मातांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवच्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय श्वतृघ्नायाम्बिदात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचारी सप्तचामीकराभाय वर्णये विश्वकर्मणे नमस्तभूमि नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येषः वश्यत्येष गभस्तुभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु तद्व एष रविप्रभुः येनमापत्सु कृष्णेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् तावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वौ वदिष्यसि
एवमुक्त्वा तदागत्यः जगाम च यदागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् क्रीडाचम्य शुचि भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमते सर्वयत्नेन महता वदे तस्य धृतो भवते अत रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहिष्यमाणः निशिचव्रपति संशयौ विदित्वा सुरगणमध्ये गतो वचस्त्वरेति ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीन् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदक्कालः यमः सोमो यपाम्पतिः पितरो वसवः साध्याः अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिदश्वसहस्राचिः सप्त सप्तैर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टामार्ताण्डहंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भेतिदेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजः सामपारगः वनवृष्टिरपामित्रः विन्ध्यवीतिप्लवङ्गः आकपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः सहस्रांशः आदित्याय नमो नमः उग्राय वीराय तारंगाय नमो नमः पद्मप्रबोधाय माताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवत्ससे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामिदात्मने प्रतग्नग्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वर्णये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वश्यत्येष गभस्ति एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापत्सु कृष्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वौ वदिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यदागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् क्रीडाचम्य शुचि भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमते सर्वयत्नेन महता वदे तस्य धृतो भवति
अतरविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहिष्यमाणः ऋषिचरपति संशयौ विदित्वा सुरगणमध्यगतो वचस्परेति ततो युद्ध परिश्रान्तं समरे विजय समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य द्रष्टुमव्यागतो रणम् उपगम्य ब्रवीन्द्रामम् अगस्त्यो भगवान् ऋषिः राम रम महाबाहो शृणुगुह्यं सनातनम् येन सर्वा नरी वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषः तेजस्वी रश्मि भावनः एष देवासुरगणान् लोकान् पातिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो दणदः कालः यमः सोमो ह्यपाम्पतिः पितरो वसवस्ताद्याः अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः कुशा गभस्तिमान् सुवर्ण सदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्व सहस्राचिः सप्त सप्तिर्मरीचिमान् तिमिरो न मतनः शम्भुः त्वष्टामाकाण्डहंसुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भेदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यज सामपारगः गणवृष्टिरपामिन्द्रः विन्ध्यवीतिप्लवङ्गवः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः सहस्रांशः आदित्याय नमो नमः उग्राय वीराय तारङ्गाय नमो नमः पद्मप्रबोधाय माताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवत्ससे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामिदात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वर्णये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जागति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रियं वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु तद्व एष रविप्रभुः येन मापत्सु कृष्णेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणितं चत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वौ वदिष्यसि एवमुक्त्वा तदागत्यः जगाम जयदागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् विराजम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदेतस्य धृतो भवति अत रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहिष्यमाणः ऋषिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्परेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करं भानो भास्करमाताण्डचण्डर
रश्मि दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते इति श्रीमद्वाल्मीकिरामायणे युद्धकाण्डे सप्तोत्तरशततमं सर्गात्मकम् आदित्यहृदयस्तोत्रं समाप्तम्।